नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् हौदु एतावत्पर्यन्तं तृतीयशेषः गतः। आम् आचार्य नवमाधिकरणं भविष्यति। तदधिगमाधिकरणं सम्यक्। तत्र पश्यतु, इदानीम् इतः प्रभृति फलविषयकः विचारः प्रवर्तते। तदधिगमे उत्तरपूर्वाखयोः अश्लेषविनाशौ तद्व्यपदेशात् इति। नाम इदानीं ब्रह्मज्ञानप्राप्त्यनन्तरं कर्म तिष्ठति वा नश्यति वा इति विषये अत्र विचारः क्रियते। अतः फलविषयकः विचारः इति। गतस्तृतीयशेषः। अथेदानीं ब्रह्मविद्याफलं प्रति चिन्ता प्रतायते। तृतीयशेषः गतः। नाम एतावत्पर्यन्तं तृतीय शेषः नाम उपासना विषयकः विचारः प्रवृत्तः खलु, सः गतः। इदानीं ब्रह्मविद्यायाः फलं यत् तद्विषये चिन्ता प्रतायते, विस्तरेण विचार्यते। इदानीं पश्यतु, तदधिगमे इति वर्तते खलु। तदधिगमे इत्यत्र तत्पदेन ब्रह्मविद्या उच्यते। तस्याः ब्रह्मविद्यायाः अधिगमे सति नाम ब्रह्मज्ञान प्राप्त्यनन्तरम् इत्यर्थः। तदधिगमे सति तद्विपरीतफलं दुरितक्षयं दुरितं क्षीयते न क्षीयते वा इति संशयः। अवगतम्। इदानीं ब्रह्मज्ञानं यदा लब्धं तदा ब्रह्मज्ञान विपरीतफलकं यत् दुरितं, नाम इदानीं ब्रह्मज्ञानेन मोक्षः भवति। ब्रह्मज्ञान विपरीतं फलं तु बन्धः, स च बन्धः दुरितात् भवति इति कृत्वा ब्रह्मज्ञान विपरीतफलकं यद् दुरितं तत् क्षीयते वा न वा इति विचारः। किं तावत् प्राप्तं? फलार्थत्वात् कर्मणः फलमदत्वा न संभाव्यते क्षयः। फलदायिनी हि अस्य शक्तिः श्रुत्या समधिगता भवतु। इदानीं कर्मणाम् अवश्यफलजनकत्वं सिद्धम् अङ्गीक्रियते सर्वैरपि। यतः ज्योतिष्टोमेन स्वर्गकामो यजेत इति श्रुतिः, अथवा मा हिंस्यात् सर्वा भूतानि इति वा श्रुतिः किं करोति? निषेधस्य निषिद्धस्य पशुहिंसादेः पापजनकत्वं, ज्योतिष्टोमादेः स्वर्गादिजनकत्वं च तत्र उच्यते। नाम अवश्यं तेन तत्फलं भवति इत्येव खलु श्रुत्या उच्यते। तर्हि फलमदत्वा कर्मणां क्षयः कथं वक्तुं शक्यते इति तेषां। नाम ब्रह्मज्ञानोदयमात्रेण कर्मणां क्षयो न भवति, कर्मणां क्षयः अनुभवेनैव भवति इति पूर्वपक्षिणाम् आशयः। अत्र फलदायिनी हि अस्य शक्तिः श्रुत्या समधिगता। यदि तत् अंतरेणैव फलभोगम् अपवृज्येत श्रुतिः कदर्थिका स्यात्। इदानीं अंतरेणैव फलभोगं नाम फलप्रदानं विनैव यदि कर्मणां क्षयः, तर्हि श्रुतिः कदर्थिका स्यात्। नाम श्रुतेः अनर्थक्यं स्यादिति अभिप्रायः अत्र। स्मरन्ति च न हि कर्म क्षीयते इति गौतमधर्मसूत्रे वर्तते इति वदन्ति। बहुत्र वर्तते। नाम फलमदत्वा कर्मणां क्षयः नैव भवति इति बहुत्र श्रूयते।
नन्वेवं सति प्रायश्चित्तोपदेशः अनर्थकः प्राप्नोति। भवतु इदानीम् एतैः किं प्रतिपादितं? ब्रह्मज्ञानेन कर्मक्षयो न भवति यतः कर्मणाम् अवश्यफलदायित्वं वर्तते, एवञ्च उपभोगेनैव कर्म क्षीयते इति। भवतु यदि उपभोगेनैव कर्मक्षयः तर्हि प्रायश्चित्तोपदेशः अनर्थकः स्यात् खलु। इदानीं केनचित् पशुहिंसा कृता, पशुहिंसायाः फलं यदा अनुभवति तदा एव पापक्षयो भवति इति यदि वदन्ति तर्हि तत्र प्रायश्चित्तादिविधानम् अनर्थकं स्यात्। प्रायश्चित्तेन कर्म न क्षीयते, अनुभवमात्रेणैव क्षीयते, उपभोगेनैव क्षीयते खलु इति चेत् नैष दोषः। प्रायश्चित्तानां नैमित्तिकत्वोपपत्तेः गृहदाहेष्ट्यादिवत् इति। नाम अत्र पूर्वपक्षिणाम् अयम् अभिप्रायः, नाम एते शुद्धमीमांसकाः अपि न सन्ति, शुद्धमीमांसकानाम् एवं रीतिर्नास्ति। एतेषां पूर्वपक्षिणाम् अत्र कः अभिप्रायः? उपभोगेनैव कर्मक्षयः, नाम फलोपभोगे सत्येव कर्मक्षयो भवति इति ते वदन्ति। फलोपभोगः प्रायश्चित्तदशायां न भवति, किन्तु तत्र किं वदन्ति? प्रायश्चित्तेन कर्मक्षयो न भवति, किन्तु तादृश कर्मसत्वे, नाम तत्र उदाहरणं किञ्चित् वदामि प्रथमतः। यदा गृहस्य दाहः भवति, फैर् आक्सिडेण्ट् इत्युच्यते खलु, यदा गृहदाहः भवति तदा गृहदाहेष्टिः इति इष्टिविधानम् एकं वर्तते। नाम गृहदाहे निमित्ते सति गृहदाहेष्टिः कर्तव्या, अन्यथा न कर्तव्या। अनेन गृहदाहस्य शान्तिर्भवति वा? शान्तिर्न भवति, किन्तु गृहदाहः निमित्तं, तत्र तन्निमित्तमात्रं दृष्ट्वा अत्र गृहदाहेष्टिः कर्तव्या। यथा ग्रहणे सति जपादिकं क्रियते खलु, जपहोमादिकं स्नानादिकं कृत्वा जपहोमादिकं क्रियते, यतः नैमित्तिकं कर्म। एवञ्च गृहदाहेष्टिः ग्रहण जपादिकम् इत्यादिकं यथा नैमित्तिकं कर्म, तथा प्रायश्चित्तादिकमपि नैमित्तिकं कर्म। तेन नैमित्तिकेन कर्मणा पापक्षयोपि न भवति, पुण्यस्य उदयोपि न भवति, प्रायश्चित्त अकरणे इतोपि प्रत्यवायः आगच्छति इत्येव अत्र अभिप्रायः। अवगतं खलु? नाम प्रायश्चित्तेन कृतस्य पापस्य क्षयो न भवति, पापस्य तु उपभोगेनैव क्षयः। तर्हि प्रायश्चित्तेन किं भवति इत्युक्तौ, प्रायश्चित्तं नैमित्तिककर्म, तत् पापं कर्म कृत्वा तदनन्तरं यदि प्रायश्चित्तं न करोति तर्हि इतोधिक पापप्राप्तिः तस्य भवति। यदा नैमित्तिकं करोति नाम प्रायश्चित्तं, तदा नूतन पापरूपं कर्म तस्य न भवति इति अत्र पूर्वपक्षिणाम् आशयः। अयम् आशयः अवगतः? आमाचार्य। वस्तुतस्तु मीमांसकाः एवं न वदन्ति, प्रायश्चित्तेन पापक्षयः भवत्येव, तत्र सन्देहः एव नास्ति। एवञ्च कर्मनाशकं द्वयम्, उपभोगः प्रायश्चित्तञ्च इति मीमांसकानाम् अभिप्रायः। अस्माकं तु सिद्धान्तिनां कर्मनाशकं त्रयं वर्तते, उपभोगः, प्रायश्चित्तम् एवं ब्रह्मज्ञानञ्च। ब्रह्मज्ञानेनापि कर्मक्षयो भवति इति सिद्धान्ते। अत्र तु पूर्वपक्षे केवलम् उपभोगमात्रेणैव कर्मक्षयो भवति, प्रायश्चित्तमपि नैमित्तिकमेव कर्म इति एतेषाम् अभिप्रायः भवतु। प्रायश्चित्तानां नैमित्तिकत्वोपपत्तेः गृहदाहेष्ट्यादिवत्, अपि च प्रायश्चित्तानां दोषसंयोगेन विधानात् भवेदपि दोषक्षपणार्थता। उक्तं खलु, मीमांसकानाम् अयम् अभिप्रायो नास्ति। अतः तन्मतमपि आदाय एते वदन्ति, भवतु दोषसंयोगेन विधानात्, नाम तद्दोषमुद्दिश्य प्रायश्चित्तविधानात् दोषक्षयार्थत्वं भवेन्नाम तत्र, किन्तु न त्वेवं ब्रह्मविद्यायां विधानमस्ति। नाम दोषादिकं नाम पूर्वकर्म अनूद्य तत् क्षपणार्थत्वेन ब्रह्मविद्याविधानं कुत्रापि न दृश्यते। अतः तत्र प्रायश्चित्तस्य
पापक्षयार्थत्वं भवतु ब्रह्मविद्यायाः तथा पापक्षयार्थत्वं नैव वर्तते अश्रवणादेव इति प्रमाणाभावात् इति फलितः अर्थः। ननु ननु अनभ्युपगम्यमाने ननु अनभ्युपगम्यमाने ब्रह्मविदः कर्मक्षये तत्फलस्य अवश्यं भोक्तव्यत्वात् अनिर्मोक्ष स्यात्। शंका भवति खलु, एकदेशिनां शंका एवमस्ति। इदानीं ब्रह्मविद्यायाः कर्मक्षयार्थत्वं नाङ्गीक्रियते, ब्रह्मज्ञानेन कर्मक्षयो न भवति इति यदि उच्यते तर्हि ब्रह्मज्ञानिनः पुनः बन्धापत्तिः स्यात्। अस्मिन् जन्मनि ब्रह्मविद्या लब्धा, किन्तु प्राचीन बहु कर्माणि सन्ति खलु, प्राचीनानि बहूनि कर्माणि सन्ति तस्य, अतः तत् कर्मवशात् पुनः जन्म स्यात्। एवञ्च ब्रह्मज्ञानिनां पुनः गर्भवासादिकं स्यात्। एवञ्च अनिर्मोक्षप्रसङ्गः इति एकदेशिनां शङ्कायां नेत्युच्यते। देशकाल निमित्तापेक्षो मोक्षः कर्मफलवत् भविष्यति, तस्मात् ब्रह्माधिगमे दुरितनिवृत्तिः इत्येवं प्राप्ते ब्रूमः। न भवतु, नेत्युच्यते देशकाल निमित्तापेक्षो मोक्षः कर्मफलवत् भविष्यति। नाम इदानीं कश्चन अधिकं पापं कृतवान् गतजन्मनि, तत्कर्मवशात् तस्य श्वसूकरादिजन्म भवेत् वस्तुतः, किन्तु अस्मिन् जन्मनि किं कृतवान् सः, ज्योतिष्टोमयागाचरणं कृतवान्। इदानीं गतजन्म पापप्रयुक्त सूकरादिजन्म भवेद्वा अथवा अस्मिन् जन्मनि वैदिकं ज्योतिष्टोमयागं कृतवान् इति कृत्वा स्वर्गप्राप्तिः स्याद्वा इत्युक्तौ नाम अधिकबलवत्वात् ज्योतिष्टोमयागस्यैव स्वर्गप्रापकत्वं भवति। नाम मरणानन्तरं स्वर्गमेव गच्छति ज्योतिष्टोमयागकर्ता, न तु पूर्वजन्मकर्म प्रयुक्त सूकरादिजन्म प्राप्नोति, नैव प्राप्नोति, स्वर्गमेव गच्छति खलु। एवमेव तस्य बहूनि कर्माणि सन्ति ब्रह्मज्ञानिनः, किन्तु ब्रह्मविद्यायाः लोकान्तरप्रापकत्वं वर्तते। एवञ्च बहूनि कर्माणि सन्ति चेदपि ब्रह्मविद्यया अयं लोकान्तरं गच्छति, तथा लोकान्तरप्राप्तिरेव मोक्षः। तत्र गत्वा पुनः आवर्तते वा नावर्तते वा इत्यत्र विचारः इदानीं न कर्तव्यः, तथा सति मोक्षः इत्यस्यैव अर्थभङ्गः आगच्छति। अतः इदानीं पूर्वपक्षिणाम् आशयः कः इत्युक्तौ, यथा ज्योतिष्टोमयागेन स्वर्गं गच्छति, नाम विरुद्धफलदायककर्मान्तरेषु सत्सु अपि ज्योतिष्टोमयागबलात् यथा स्वर्गं गच्छति, तथा ब्रह्मविद्याबलात् अयं लोकान्तरं प्राप्नोति, स एव मोक्षः, लोकान्तरप्राप्तिरेव मोक्षः एवम् उपपादयितुं शक्यते। तस्मात् न ब्रह्माधिगमे दुरितनिवृत्तिः इत्येवं प्राप्ते ब्रूमः। ब्रह्माधिगमे दुरितनिवृत्तिर्नास्ति इति पूर्वपक्षे प्राप्ते उच्यते। तदधिगमे उत्तरपूर्वाघयोः अश्लेषविनाशौ तद्व्यपदेशात्। प्रथमतः सूत्रार्थं परिशीलयामः। तदधिगमे इत्यस्य अर्थः उक्तः खलु, तस्याः ब्रह्मविद्यायाः अधिगमे नाम प्राप्तौ किं भवति, उत्तरपूर्वाघयोः अश्लेषविनाशौ भवतः। पूर्वाघस्य नाम इतः पूर्वं यः अघः कृतः तस्य अघस्य नाशः विनाशः। अघः इत्युक्ते पापः वा? पापः इत्येव, किन्तु अग्रे स्पष्टी भविष्यति। उभयोः नाम पुण्यपापयोरुभयोरपि मिलित्वैव अत्र अघशब्दार्थत्वम्, उभावपि मिलित्वा अत्र अघशब्देन उच्यते। एवञ्च ब्रह्मज्ञानेन पुण्यपापयोरुभयोरपि पूर्वतनयोः पुण्यपापयोरुभयोरपि विनाशः ब्रह्मज्ञानेन। उत्तरभावी पुण्यपापयोः इदानीं पापं करोति वा न वा इति विचारः इदानीं न कर्तव्यः, न क्रियते। यदि तथा पापं कर्म क्वचित् दृश्यते चेदपि अश्लेषः नाम श्लेषो नाम स्पर्शः, अश्लेषो नाम अस्पर्शः। ब्रह्मज्ञानात् प्राक् यद्यत् कृतं
तत्सर्वमपि नश्यति ब्रह्मज्ञानोत्तरं यद्यत् क्रियमाणमिव दृश्यते तेन सह लेपो न भवति इत्यर्थः लभ्यते अवगतं खलु पूर्वाघस्य विनाशः उत्तराघस्य तु अश्लेषः इति ज्ञातव्यम् अतः उत्तरपूर्वाघयोः अश्लेषविनाशौ तद्व्यपदेशात् तथा व्यपदेशात् नाम वैदिकं प्रमाणम् अत्र वर्तते वेदे तथा उक्तत्वात् इति इदानीं पश्यामः अत्र किमस्ति इति तदधिगमे ब्रह्माधिगमे सति उत्तरपूर्वाघयोः अश्लेषविनाशौ भवतः उत्तरस्य अश्लेषः पूर्वस्य विनाशः अत्रैव स्पष्टं भाष्ये दत्तं कस्मात् तद्व्यपदेशात् तथा हि ब्रह्मविद्याप्रक्रियायां संभाव्यमान संबंधस्य आगामिनः दुरितस्य अनभिसंबंधं विदुषः व्यपदिशति यथा पुष्करपलाश आपो न श्लिष्यन्त एवमेवं विधि पापं कर्म न श्लिष्यते पुष्करपलाशः इति जानन्ति खलु पद्मस्य पत्रं भगवद्गीतायामपि अस्ति पद्मपत्रं वर्तते खलु एवञ्च प्रकृते पुष्करपलाशस्य यथा अद्भिः संस्पर्शो न भवति तथा एवं विधि नाम ब्रह्मज्ञानवति पुरुषे नाम ब्रह्मज्ञानवति जीवे पापं कर्म न श्लिष्यते नैव स्पर्शं प्राप्नोति इति नाम पाप्मना कर्मणा स्पर्शः न भवति इति उत्तरस्य अश्लेषः अत्र उपदिष्टः तथा विनाशमपि पूर्वोपचितस्य दुरितस्य व्यपदिशति तद्यथेशीकातूलम् अग्नौ प्रोतं प्रदूयेत एवं हास्य सर्वे पाप्मानः प्रदूयन्ते इशीकातूलम् इत्युक्तौ इदानीं काटन् इत्युच्यते खलु काटन् पीस् तत् यदा अग्नौ प्रक्षिप्यते अग्नौ प्रक्षिप्तं इशीकातूलं किं भवति प्रदूयेत दग्धं भवति तद्वदेव अस्य सर्वे पाप्मानः प्रदूयन्ते दग्धाः भवन्ति इति एवञ्च पूर्वोपात्तस्य दुरितस्य नाशः तदुत्तरं ब्रह्मज्ञानोत्तरं क्रियमाणमिव दृश्यमानं सर्वमपि कर्म न श्लिष्यते इत्युक्तं क्रियमाणमेव दृश्यमानम् इति कुतः इति अग्रे स्पष्टी भविष्यति अत्रैव पश्यतु भवतु तदनन्तरम् अयमपरः कर्मक्षयव्यपदेशः भवति भिद्यते हृदयग्रन्थिः छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे बहु प्रसिद्धमस्ति तस्मिन् परावरे अवरात् परः परावरः तस्मिन् परावरे नाम परमात्मनि दृष्टे सति किं भवति हृदयग्रन्थिः भिद्यते हृदयग्रन्थिः इत्युक्तौ चिदचित् तादात्म्यम् इतः पूर्वं गुहाप्रविष्टाधिकरण परिशिष्टभाष्ये एकः विचारः आचार्यैः कृतः वर्तते नाम तत्र कस्य अहं पदार्थत्वं कर्तृत्वादिकं कस्य इति विचार्य शुद्धे चैतन्ये कर्तृत्वं विकाररूपं कर्तृत्वं वक्तुं न शक्यते भवतु तर्हि मनसि अंतःकरणे वक्तुं शक्यते वा इत्युक्तौ मनः अत्यन्तं जडम् एवञ्च अत्यन्त जडे मनसि कर्तृत्वं वक्तुं न शक्यते अत्यन्त शुद्धप्रकाशे चैतन्येपि कर्तृत्वादिकं वक्तुं न शक्यते तर्हि कुत्र कर्तृत्वम् अहं पदार्थत्वं कुत्र इत्युक्तौ चिदचित् ग्रन्थेः इति तत्र उक्तं नाम तादात्म्येन एकत्वमापन्नयोः आत्म अनात्मनोः उभयोः मिलित्वैव कर्तृत्वं भोक्तृत्वम् इत्यादिकम् एवञ्च तादृशी या ग्रन्थिः वर्तते सा ग्रन्थिः हृदयग्रन्थिः भिद्यते नाम हृदयग्रन्थेः भङ्गः भवति ततः परम् अहमित्यभिमानः तस्य न भवति इत्यभिप्रायः एवञ्च परावरे दृष्टे सति तादृश कर्तृत्वाद्याश्रयः आश्रयभूता या हृदयग्रन्थिः सा हृदयग्रन्थिः भिद्यते एवञ्च तद्वशादेव क्षीयन्ते सर्वसंशयाः छिद्यन्ते सर्वसंशयाः क्षीयन्ते च अस्य कर्माणि तस्मिन् दृष्टे परावरे क्षीयन्ते इति
भवतु एतावत्पर्यन्तं ज्ञातं खलु इदानीं पूर्वपक्ष उक्तीनां खण्डनं कर्तव्यं तदेव यदुक्तं अनुपभुक्तस्य अनुपभुक्तफलस्य कर्मणः क्षयकल्पनायां शास्त्रं कदर्थितं स्यात् इति नैषदोषः खलु नाम फलभोगं विनैव कर्मणां नाशः यदि उच्येत तर्हि शास्त्रं अनर्थकं स्यात् इति यदुक्तं नैषदोषः कुतः न हि वयं कर्मणः फलदायिनीं शक्तिम् अवजानीमहे नाम अवमानः इत्युच्यते खलु नाम फलदानशक्तिः कर्मणां वर्तते इत्यस्मिन् विषये अस्माकं विवादो नास्ति तथा शक्तिर्नास्ति इति अस्माभिर्नोच्यते शक्तिर्वर्तते तर्हि किं भवति किं न भवति इत्युच्यते इत्युक्तौ विद्यते एव सा शक्तिः कर्मणां विद्यते एव सा तु विद्यादिना कारणान्तरेण प्रतिपद्यते इति वदामः नाम कर्मणां शक्तिर्वर्तते इदानीं तत्र मुक्तावली पठिता खलु पठिता स्यात् तदा इदानीं यथा अग्निसंयोगः दाहकः किन्तु तत्र मणिः प्रतिबन्धकः वर्तते वह्नेः दाहकशक्तिर्वर्तते दाहशक्तिमति वह्नौ मणिः किं करोति प्रतिबन्धं करोति एवमेव अत्रापि विद्यया कर्मणां शक्तिप्रतिबन्धः भवति तेषां शक्तिर्वर्तते किन्तु तस्य प्रतिबन्धः भवति नाम वादरूपेण अत्र समाधानं केवलं तदेव पश्यतु विद्यते एव सा तु विद्यादिना कारणान्तरेण प्रतिबध्यते इति वदामः शक्तिसद्भावमात्रे च शास्त्रं व्याप्रियते न प्रतिबन्धयोरपि सत्यं खलु इदानीं ज्योतिष्टोमयागस्य स्वर्गदायिनी शक्तिर्वर्तते इति शास्त्रं वदति तत्र प्रतिबन्धं वा अप्रतिबन्धं वा शास्त्रं न वदति इदानीं ज्योतिष्टोमयागं कृतवान् कृत्वा च अनन्तरकाले बहूनि दुष्कर्माणि कृतवान् अत्यन्तं ज्योतिष्टोमापेक्षया अधिकं दुष्कर्म तेन आचरितम् इदानीं किं भवति दुष्कर्मफलमेव प्राधान्येन प्राप्नोति सः खलु इदानीं तत् प्रतिबन्धकं सञ्जातं तथा कदाचित् प्रतिबन्धादिकं स्यात् नाम अस्माभिरपि गणना कर्तुं न शक्यते श्रुतिरपि किं वदति कर्मणां शक्तिर्वर्तते इत्येव वदति न तु प्रतिबन्धः भवति वा न वा इत्यस्मिन् विषये विचारं न करोति श्रुतिः न हि कर्म क्षीयते इत्येतदपि स्मरणम् औत्सर्गिकं न हि भोगादृते कर्म क्षीयते तदर्थत्वात् इति तदेव वदन्ति यत्र गौतमधर्मसूत्रे न कर्म क्षीयते इत्युक्तं खलु न कर्म क्षीयते इति केवलम् औत्सर्गिकाभिप्रायेण असति बाधके कर्म न क्षीयते इत्येव तत्र अभिप्रायः कर्म न क्षीयते इत्युक्तौ कदापि न क्षीयते वा भोगाद्वा क्षीयते इति वक्तव्यं खलु नाम तत्र एवम् अभिप्रायः स्यात् कर्मनाशक असमवधाने नाम कर्मनाशकानां कारणानाम् असमवधाने सति कर्म न क्षीयते इत्यभिप्रायः गौतमधर्मसूत्रवाक्यस्य अतः किं भवति यदा ब्रह्मविद्या इति कर्मनाशकस्य समवधानं तदा कर्म अवश्यं नश्यति तेन सह इदानीं सूत्रस्य विरोधः कोऽपि नास्ति अवगतम् न हि भोगादृते कर्म क्षीयते तदर्थत्वात् इष्यते एव तु प्रायश्चित्तादिना तस्य क्षयः सर्वं पाप्मानं तरति ब्रह्महत्यां योश्वमेधेन यजते य उचैनमेवं वेद इत्यादि श्रुतिस्मृतिभ्यः एवञ्च प्रायश्चित्तादिना तु अवश्यं कर्मक्षयः वक्तव्यः भोगं विनैव तत्र स्पष्टं वाक्यं वर्तते इदानीं वाक्यान्तरस्य प्राबल्यम् अङ्गीकर्तुं प्रायश्चित्तवाक्यस्य दौर्बल्यं न कल्पनीयं खलु निरर्थकत्वं स्यात् तर्हि एकस्य वाक्यान्तरस्य अतः तत्र किं वक्तव्यम् इत्युक्तौ भोगो वा प्रायश्चित्तादिकं वा कर्मनाशकं यावत्पर्यन्तं नायाति
तावत्पर्यन्तं कर्म न क्षीयते इत्येव वक्तव्यं। तथा सति प्रकृते विरोधः कोऽपि नास्ति इत्येव अभिप्रायः। यत्तु उक्तं नैमित्तिकानि प्रायश्चित्तानि भविष्यन्ति इति तदसत् दोषसंयोगेन चोद्यमानानाम् येषां दोषनिर्घात फलसम्भवे फलान्तरकल्पना अनुपपत्तेः। कैश्चित् मध्ये प्रविश्य उक्तं खलु, नाम नैमित्तिकानि कर्माणि भवन्ति प्रायश्चित्तादीनि इति, तथा नैव वक्तव्यम्। दोषक्षपणार्थत्वेन विहितानि प्रायश्चित्तादीनि स्पष्टं दृश्यते, तदेव उक्तं खलु, सर्वं पाप्मानं तरति तरति ब्रह्मविद्यां योऽश्वमेधेन युज्यते। एवञ्च अश्वमेधयागेन ब्रह्महत्यादि सर्वपाप्मनां विनाशो भवति इति साक्षात् अवगम्यमाने तादृश अर्थे च संभवति। नाम तादृश सर्वपापक्षयार्थत्वम् अश्वमेधयागस्य संभवति चेत् तद् विहाय मुख्यार्थं तं विहाय अन्यार्थता न कल्पनीया खलु, वाक्यस्य तथा न कल्पनीयम्। एवञ्च किं भवति, प्रायश्चित्तादीनां दोषक्षपणार्थत्वम् अङ्गीकर्तव्यमेव भवति। दोषनिर्घातफलसम्भवे फलान्तरकल्पना अनुपपत्तेः। यत्पुनरेतदुक्तं न प्रायश्चित्तवत् दोषक्षयोद्देशेन विद्याविधानम् अस्ति इति अत्र ब्रूमः। इदं सर्वम् अङ्गीकृत्य पूर्वपक्षिणा अन्ते किञ्चित् उक्तं। किमिति? दोषक्षपणार्थत्वेन प्रायश्चित्तादीनां विधानमिव प्रकृते विद्यायाः तथा विधानं नास्ति। दोषक्षपणार्थत्वेन पुण्यपापक्षपणार्थत्वेन विधानं नैव दृश्यते। अतः अत्र प्रायश्चित्तसाम्यं नास्ति इति वदन्ति खलु, तत्र उच्यते। अत्र ब्रूमः, सगुणासु तावद् विद्यासु विद्यते एव विधानं, तासु च वाक्यशेषे ऐश्वर्यप्राप्तिः पापनिवृत्तिश्च विद्यावतः उच्यते। तयोश्च अविवक्षाकारणं नास्ति इत्यतः पाप्मप्रहाणपूर्वक ऐश्वर्यप्राप्तिः तासां फलं निश्चीयते। तत्र पूर्वमुक्तं खलु, अत्र यथा पुष्करपलाश आपो न श्लिष्यन्त एवमेवं विधि पापं कर्म न श्लिष्यते इति वर्तते खलु वाक्यं, श्रुतिवाक्यं, छान्दोग्यवाक्यम्। इदञ्च छान्दोग्यवाक्यं सगुणविद्याप्रकरणे वर्तते। एवञ्च सगुणविद्यया पाप्मा संस्पर्शः तत्र स्पष्टं प्रतीयते। इदानीं यथा प्रायश्चित्तादीनां दोषक्षपणार्थत्वेन विधानं, तद्वत् सगुणविद्यायाः अपि दोषक्षपणार्थत्वेन विधानं स्पष्टम् अवगम्यते खलु। अवगम्यमाने कुतः सः अर्थः न गृह्यते? तयोश्च अविवक्षाकारणं नास्ति। तादृशार्थः अविवक्षितः इति वक्तुम् अत्र युक्तिः कापि नास्ति। एवञ्च वाक्यात् तत्र किं प्रतीयते? ब्रह्मविद्ये नाम सगुणोपासनेन कर्मणां अश्लेषविनाशौ भवतः इति स्पष्टं वाक्यात् अवगम्यते सगुणविद्यायां। तत्र अविवक्षाकारणं किमपि न दृश्यते। अतः तत् सगुणविद्यायां तावत् अङ्गीकर्तव्यमेव भवति, सगुणविद्यायाम् अङ्गीकर्तव्यं भवति इति प्रथमतः निरूपितं। तदनन्तरं निर्गुणायान्तु विद्यायां यद्यपि विधानं नास्ति, तथापि अकर्त्रात्मत्व बोधात् कर्मप्रदाः सिद्धिः अश्लेष इति च आगामिषु कर्मसु कर्तृत्वमेव न प्रतिपद्यते ब्रह्मवित् इति दर्शयति। भवतु। इदानीं निर्गुणविद्यायां तथा दोषक्षपणार्थत्वेन विधानं नैव दृश्यते, तथापि भिद्यते हृदयग्रन्थि छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे इत्यत्र लिङ्गात् अवगम्यते। तदेव उच्यते, नाम विधानं साक्षात् श्रुत्यर्थविधानं नैव दृश्यते, तथापि सामर्थ्यात् मन्त्रलिङ्गात् इत्युच्यते। नाम वाक्यस्य तादृश अर्थप्रतिपादकत्वं वर्तते। ब्रह्मज्ञानेन कर्म क्षीयते इति,
एवञ्च सामर्थ्यात् अवगम्यते विद्यायाः कर्मक्षयार्थत्वम् अस्ति इति। भवतु। एवञ्च प्राचीनकर्मणां क्षयः भवति इति, दाहः भवति इति ज्ञातम्। उत्तरकर्मणाम् अश्लेषः भवति इत्युक्तं खलु। तत्र का युक्तिः इत्युक्तौ इदानीम् अस्माकं पुण्यपाप्मनाम् उदयः कदा भवति इत्युक्तौ यदा अहं करोमि इति कर्तृत्वम् अभिसन्धाय यदि कर्म करोति तर्हि कर्तृत्वसामानाधिकरण्येन तत्र पुण्यस्य वा पापस्य वा उत्पत्तिर्भवति खलु। नाम अहं करोमि इति बुद्धिसत्त्वे एव तत्र पुण्यस्य वा पापस्य वा उदयः। ब्रह्मविद्योदयानन्तरं तु तस्य अहम् इति वा कर्ता इति वा बुद्धिः तथा न भवति, भ्रमो न भवति। एवञ्च कर्तृत्वाभिमानरहितस्य तस्य ब्रह्मज्ञानिनः कथं पुण्यपापमहोदयः स्यात्। अवगतम्। इदानीं पाषाणः कश्चन वर्तते। अयं पाषाणः कथञ्चित् उपरिष्टात् आगत्य कस्यचित् शिरसि पतितं, सः मृतः। इदानीं पाषाणस्य दोषः आगच्छति वा? नागच्छति। कुतो नागच्छति? तस्य अहं करोमि इति अहंभावना कोऽपि नास्ति, अहंत्व अभिमानः नास्ति पाषाणस्य। तद्वत् अस्यापि ब्रह्मज्ञानिनः शरीरे अहमित्यभिमानः यदि न भवति तर्हि अवश्यं तस्य अश्लेषः भवत्येव, कर्मभिः अश्लेषः अवश्यं भवति इति स्पष्टमस्ति। नाम सर्वं कर्म शरीरं करोति, शरीरं करोति, अहं न करोमि इति भेदबुद्धिः यस्य वर्तते तस्य तु अवश्यं कर्म नोत्पद्यते इति। एवञ्च अश्लेषः विना। वदतु। शरीरं करोति इति उक्तवान् खलु। किं भो? शरीरं करोति इति उक्तवान्। शरीरं जडपदार्थः, तस्य कर्तृत्वं कथं सम्भवति? सत्यं सत्यं। वस्तुतः केवलस्य शरीरस्य कर्तृत्वं नैव वर्तते, किन्तु ब्रह्मज्ञानिनां दृष्टिः एवं वर्तते, अहं केवलं साक्षिवत् स्थितः, केवलं साक्षी। साक्षी नाम केवलं प्रकाशकः, शरीरस्य चालकः। नाम अहं करोमि इति बुद्धिः तस्य न भवति। नाम किं चलति इदानीं, कुत्र एवं चिन्ता कर्तव्या इति पश्यामः। इदानीं श्रीकृष्णेन तत्र उक्तं लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि इति अस्ति खलु। श्रीकृष्णस्य वचनं वर्तते। लोकसङ्ग्रहार्थं कर्म कर्तव्यम् इति श्रीकृष्णेन उक्तं, तथा कृत्वा च कर्मणा लेपो न भवति इति च श्रीकृष्णेन प्रतिपादितं। कर्म करोति किन्तु कर्मलेपो न भवति इत्युक्तौ कथं तत् सम्भवति इत्युक्तौ तत्र युक्तिद्वयं वर्तते। प्रथमतः यागे कस्य अधिकारः इत्युक्तौ त्रैवर्णिकानाम् अधिकारः इति वर्तते खलु। साधारणेन तदेव वक्तव्यम्। इदानीं त्रैवर्णिकत्वं नाम किं? ब्राह्मणत्वं वा क्षत्रियत्वं वा किञ्चित्, नाम सर्वमपि शरीरस्यैव धर्मः। त्रैवर्णिकत्वम् इति शरीरस्य धर्मः। शरीरस्य धर्मं त्रैवर्णिकत्वम् आत्मनि आरोप्य अहं त्रैवर्णिकः, मम अधिकारो वर्तते इति चिन्तयित्वा, इदं कर्म ममैव वर्तते इति चिन्तयित्वा यः करोति तस्यैव फलम् आगच्छति। यस्य तु शरीरस्यैव ब्राह्मणत्वादिकं मम नास्ति ब्राह्मणत्वादिकम् इति यदा ज्ञानं तस्य भवति आगच्छति, तदा किं भवति? तस्य अधिकार एव नास्ति। अनधिकारिणा कृतं कर्म किं भवति? फलं न ददाति खलु। अनधिकारिणा कृतस्य कर्मणः फल अजनकत्वमेव इति रीत्या तस्य ब्राह्मण्यादि अध्यासाभावात् यत्किञ्चित् कर्म कृतं चेत् तत् केवलं कर्ममात्रं भवति, न तु पुण्यपापादि जनकं कर्म। अवगतं? केवलं कर्म। इदानीं कश्चन बालकः आगत्य स्वाहा इत्युक्त्वा आज्यं भवति खलु, तत् होमे प्रक्षिप्तवान् एवम्। इदानीं तस्य किम् आगच्छति? किमपि न आगच्छति। तत्र तस्य घृतस्य वेस्टेज् भवति केवलं खलु। एवमेव लोकसङ्ग्रहमेवार्थं सम्पश्यन् कर्तुमर्हसि इत्यत्र ब्राह्मणत्वादि अधिकारिविशेषणस्य
अधिकारिविशेषणं यद् ब्राह्मणत्वादिकं त्रैवर्णिकत्वादिकं तत् आत्मनि अनभिसन्धाय अभिमानम् अकृत्वा कर्तव्यं, तदा तु कर्मणा लेपो न भवति इति मुख्यः अर्थः। इदमेव शरीरं करोति अहं न करोमि इत्यत्र पर्यवस्यति, पर्यवसानं तथा भवति। नाम अहं केवलं प्रेरणां करोमि, करोति तु शरीरमेव, अहं न करोमि इति तस्य भावना। इदानीं तत्र एते भवन्ति, इदानीं कश्चन समीचीनः गुरुः भवति, समीचीनः गुरुः वदति एवं पठतु, परीक्षायाम् इदम् आगच्छति एवं वदतु, अथवा वाक्यार्थसभायाम् एवं वदतु इति सम्यक् उक्त्वा शिष्याणां कृते प्रेषयति। वाक्यार्थः सम्यक् आगच्छति, तदनन्तरं सर्वे आगत्य प्रशंसां कुर्वन्ति सम्यक् पाठितम् इति। तदा समीचीनः गुरुः किं वदति, अहं किमपि न कृतवान्, केवलं बोधितवान्, साक्षिमात्रेण सूचनां दत्तवान्, तैरेव अभ्यासः कृतः, एवञ्च तेषामेव तत्फलम्, अहं किमपि न कृतवान् इति वदति वा न वा? केवलं न वदति, तस्य अन्तः सैव दृष्टिर्भवति। एवमेव ब्रह्मज्ञानिनः तत्र केवलं प्रेरकत्वं, गुरुः यथा प्रेरयति तथा, अहं न करोमि केवलं शरीरं करोति इतिवत् स्थितिः तस्य भवति, इतरेषाम् अज्ञानिजनानामिव न भवति इत्यभिप्रायः। अयं विशेषः अवगतः? एवञ्च विदुषा ब्रह्मज्ञानिना कृतं कर्म फलाय न भवति, नाम अस्य सङ्गं न जनयिष्यति इति अत्र अभिप्रायः। अश्लेषः इति च आगामिषु कर्मसु कर्तृत्वमेव न प्रतिपद्यते ब्रह्मवित् इति दर्शयति। अश्लेषः इत्यनेन किम् उच्यते? आगामिकर्मसु तस्य कर्तृत्वमेव न भवति इत्युच्यते। अतिक्रान्तेषु तु यद्यपि मिथ्याज्ञानकर्तृत्वं प्रतिपेदे इव, सः पूर्वं मिथ्याज्ञाननिमित्तं कर्तृत्वं प्राप्तवानिव पूर्वमासीत्, किन्तु ब्रह्मज्ञानोत्तरं तु कर्तृत्वम् अपगतं। यतः चिदचित् ग्रन्थिः नष्टा, भिद्यते हृदये ग्रन्थिः इत्युक्तं खलु, अतः तत्र कर्तृत्वं नैव प्राप्नोति। अतः तस्य कर्तृत्वसमानाधिकरणमेव भोक्तृत्वम् इति कृत्वा कर्तृत्वाभावात् फलं पुण्यपापादिकमपि नागच्छति इत्यभिप्रायः। पूर्वसिद्ध कर्तृत्व भोक्तृत्व विपरीतं हि त्रिष्वपि कालेषु अकर्तृत्व अभोक्तृत्व स्वरूपं ब्रह्मास्मीति नेतः पूर्वं कर्ता भोक्ता वा अहमासं नेदानीं नापि भविष्यत् काले इति ब्रह्मविद् अवगच्छति। तत्र स्पष्टं ब्रह्मज्ञानिनः ज्ञानाकारः कथं वर्तते, अनुभवः कीदृशः वर्तते इति सूचना दत्ता। पश्यतु तत्र पूर्वसिद्ध कर्तृत्व भोक्तृत्व विपरीतं हि त्रिष्वपि कालेषु अकर्तृत्व अभोक्तृत्व स्वरूपं ब्रह्म अहमस्मि। नाम पूर्वं कर्तृत्व भोक्तृत्वादिकं यदासीत् मम तद्विपरीतं स्वरूपं मम वर्तते, अकर्तृत्व अभोक्तृत्वादि स्वरूपं ब्रह्म अहमस्मि। नेतः पूर्वं नाम इदानीं तथा अस्मि इति न, पूर्वमपि अहं कर्तृत्व भोक्तृत्व विशिष्टः नासं, तदापि अकर्तैव अहं, तदेव नेतः पूर्वमपि कर्ता भोक्ता वा अहमासं नेदानीं नापि भविष्यत् काले इति ब्रह्मविद् अवगच्छति। नाम त्रैकालिकनिषेधः अत्र प्रतीयते कर्तृत्वादीनाम्, एवं ब्रह्मविदाम् अनुभवः भवति। नेदानीं न भविष्यत् काले इति एवमेव च मोक्षः उपपद्यते। अन्यथा हि अनादिकालप्रवृत्तानां कर्मणां क्षयाभावे मोक्षाभावः स्यात्। इदानीं प्रधाना युक्तिः इयमेव वर्तते। किमिति? इदानीं संसारः अनादिः इत्येव वक्तव्यम्, अन्यथा प्रथमजन्मविषये का अस्ति इति चिन्ता आगच्छति।
नाम संसारस्य अनादित्वं तु सर्वैः तान्त्रिकैः अवश्यम् अङ्गीकर्तव्यं, तत्र गत्यन्तरं नास्ति। इदानीम् अनादिकालप्रभृति बहूनि कर्माणि कृतानि जीवेन। इदानीं सर्वेषां कर्मणाम् उपभोगेन क्षयस्तु कदापि न भवति। पूर्वतनानां कर्मणां क्षयः भवति चेत् नूतनानि इतोऽधिकानि आगच्छन्ति कर्माणि। अतः कर्मणाम् अन्तत्वं कदापि नाम ज्ञानं विना कर्मणां अन्तवत्वं द्रष्टुं नैव शक्यते। अतः किं वक्तव्यं, कर्मणां नाशकं किञ्चित् अङ्गीकर्तव्यं, तच्च ब्रह्मज्ञानं। ब्रह्मज्ञानेन सर्वकर्मनाशो भवति इत्यङ्गीकारे सत्येव मोक्षः इत्युपपद्यते, अन्यथा अनिर्मोक्षप्रसङ्ग एव स्यात् इति। अन्यथा हि अनादिकालप्रवृत्तानां कर्मणां क्षयाभावे मोक्षाभावः स्यात्। न च देशकालनिमित्तापेक्षः मोक्षः कर्मफलवद् भवितुमर्हति अनित्यत्वप्रसङ्गात्। पूर्वं चिन्तितं खलु, स्वर्गप्राप्तिवत् मोक्षप्राप्तिरपि लोकान्तरप्राप्तिरेव। अतः कर्मान्तरसत्त्वेपि ब्रह्मविद्याबलात् मोक्षरूपं ग्रामान्तरं गच्छति इव इतिवत्, लोकान्तरं गच्छति इव इतिवत् यदुक्तं तन्नास्ति, तथा नैव सम्भवति। तदा मोक्षस्य अनित्यत्वप्रसङ्गात्। नाम यदि गत्या प्राप्नोति तर्हि आगतिः कदाचित् स्यात् जन्यत्वाच्च। एवञ्च प्राप्यत्वं वा विकार्यत्वं वा इदं सर्वमपि कदाचित् नश्यति। अतः मोक्षस्य अनित्यत्वप्रसङ्गात्। तस्मात् ब्रह्माधिकमे दुरितक्षयः इति स्थितं। सम्यक् अवगतं। ब्रह्माधिगमे दुरितक्षयः भवत्येव इति सिद्धान्तः अत्र स्थापितः। भवतु सन्देहः, केऽपि सन्देहाः सन्ति चेत् पृच्छन्तु। अस्मिन् विषये वा पूर्वाधिकरणेषु वा? महोदय, पृच्छतु। अत्र पूर्वं उक्तवान् खलु अहम् अस्मि, नाम कर्तृत्व भोक्तृत्व स्वरूपः अहमस्मि इत्यकारकः बुद्धिः जायते। सम्यक्। नाम यदा वदामि अहमस्मि, तदा अहं विहाय अन्यः कश्चित् अस्ति इति आयाति वा इत्यकारक अहमस्मिका या बुद्धिः अस्ति तत्रापि तु बाधा भवति खलु। समीचीनः प्रश्नः, सम्यक् अस्ति। नाम भवताम् अयम् अभिप्रायः, अहं ब्रह्म अस्मि इत्युक्तौ मदतिरिक्तः कश्चन अस्ति इति आयाति, फलितार्थः सः आयाति। तेन अद्वैतभङ्गः आगच्छति, अद्वितीयत्वं न बुद्धम् इत्येव स्यात् इति। नाम तत्र एका मर्यादा वर्तते। नाम एवमस्ति, समन्वयः एवं कुर्वन्ति, बाधायां सामानाधिकरण्यमिति कदाचित् श्रुतं स्यात्। नाम यद्रजतं सा शुक्तिः योयस्थाणुरेष पुमान् इति। अत्र कः अर्थः इति किञ्चित् विचारयामः। नाम पूर्वं रजतत्वेन यद्दृष्टं तत् न रजतं किन्तु शुक्तिरेव। किन्तु वाक्यप्रयोगः कथमस्ति, यद्रजतं सा शुक्तिः इति वर्तते। रजतं शुक्तिः इति तत्र नाभिप्रायः। नाम रजतस्य शुक्तित्वमस्ति इति। तर्हि किं, यत्पूर्वं रजतत्वेन दृष्टं, रजतबुद्ध्या यद्दृष्टं तत् न रजतम् अपि तु शुक्तिरेव इति। एवमेव योऽयं स्थाणुः पुमानेशः पुंधिया स्थाणुधीरिव ब्रह्मास्मीति धिया शेषः ह्यहं बुद्धिर्निवर्तते इति वार्तिकम् एकं वर्तते। नाम एकस्मिन् स्थाणौ नाम एकत्र क्वचित् अयं स्थाणुः इति प्रथमतः भ्रमः जातः। तदनन्तरं योऽयं स्थाणुः सः पुमान् इति ज्ञानम् आगच्छति। नाम एतावत्पर्यन्तं स्थाणुरिति यः दृष्टः सः न स्थाणुः अपि तु पुमान्, कश्चन पुरुषः इति। इदानीं किं भवति, पुरुषत्वबोधेन स्थाणुत्वबोधनिवृत्तिः। एवञ्च बाधायाम् अत्र सामानाधिकरण्यम्। एवञ्च प्रकृतेऽपि किं कर्तव्यम् इत्युक्तौ, अहं ब्रह्म इत्युक्तौ यत् एतावत्पर्यन्तम् अहमिति यत् चिन्तितं, नाम अहन्त्वेन यद् दृष्टं
तत् अहं न किन्तु ब्रह्मैव। अवगतम्? अहं नाम परिच्छिन्नः पदार्थः, अयं तु इतर भेद प्रतियोगी। नाम सः मदन्यः इति रीत्या इतर भिन्नः सः, इतर भिन्नत्वेन प्रतीयमानः सः अहं पदार्थः। एवम् अहं पदार्थत्वेन यः पूर्वं ज्ञातः सः वस्तुतः अहं न किन्तु ब्रह्मैव। योऽयं स्थाणुः सः पुमान् यद्रजतं सा शुक्तिः इतिवत् यदहं तद् ब्रह्म इति तत्र अभिप्रायः। अहं ब्रह्म इत्युक्तौ अहमेव ब्रह्म सः न इति नार्थः, अपि तु एतावत्पर्यन्तम् अहमिति यच्चिन्तितं तदहं न अपि तु ब्रह्मैव। प्रश्नस्य समाधानम् आगतं वा? इतोपि बाधाय सामान्यधिकरणमिति उक्तं। सा विषयः एकवारं। सत्यं, बाधायां सामानाधिकरणम् इत्युच्यते। आमां, सः विषयः एकवारम् इति उच्यते। नाम बाधायां सामानाधिकरण्यं नाम किम् इति अपेक्षितं वा? आमां, सः विषयः तद्विषयं वदामि। उच्यते। बाधायां सामानाधिकरण्यं नाम इदानीं नीलम् उत्पलम् इति स्वीकरोतु। नीलम् उत्पलम् इत्यत्र एकत्र विषये सामानाधिकरण्यं वर्तते। नीलं नाम किं? नीलरूपविशिष्टः पदार्थः। नैयायिकरीत्या समन्वयं कुर्मः। नीलं नाम नीलरूपविशिष्टः, उत्पलं नाम उत्पलं द्रव्यं पुष्पं, नीलरूपविशिष्टाभिन्नम् उत्पलम् इति तत्र अभिप्रायः। नाम नीलविशिष्ट उत्पलयोः ऐक्यं तत्र प्रतीयते खलु। एवमेव अत्र नाम यद् रजतं सा शुक्तिः इत्यत्र रजतं शुक्तिः इति पदद्वयम् अस्ति खलु। यथा नीलाभिन्नम् उत्पलम् इत्युक्तं तद्वत् रजताभिन्नं शुक्तिः, रजताभिन्नः शुक्तिपदार्थः, रजताभिन्नं शुक्तिशकलम् इति तत्र अभेदमादाय ऐक्यमादाय, अभेदो नाम ऐक्यम्, ऐक्यमादाय अत्र सामानाधिकरण्यं वक्तुं न शक्यते। नाम पदयोः एकार्थबोधकत्वं सामानाधिकरण्यं। सामानाधिकरण्यं नाम किं? समाने अधिकरणे वृत्तित्वं खलु। समाने अर्थे वृत्तित्वं नाम एकमेव अर्थं पदद्वयं यदा बोधयति तदा पदद्वयस्य सामानाधिकरण्यम् अर्थे। किन्तु अत्र अर्थे सामानाधिकरण्यम्, एकत्र पदार्थे सामानाधिकरण्यं न घटते। तर्हि कुत्र घटते? बाधायां। बाधो नाम रजतबाधः, नाम रजताभाववती अथवा रजतत्वाभाववती शुक्तिशकले शुक्तिपदार्थस्य रजतपदस्य सामानाधिकरण्यं। नाम यद् रजतं सा शुक्तिः इत्यत्र रजतपदस्य न रजतम् अर्थः, अपि तु रजतत्वाभाववत् अर्थः। रजतत्वाभाववत् शुक्तिशकलं स एव रजतशब्दस्य तत्र अर्थः वक्तव्यः प्रथमशब्दस्य। यद् रजतं सा शुक्तिः इत्यत्र एवञ्च रजताभाववद् अभिन्नं शुक्तिशकलं, रजतत्वाभाववद् अभिन्नं शुक्तिशकलम्। एवमेव स्थाणुत्वाभाववद् अभिन्नः पुरुषः इति। एवमेव अहन्त्वाभाववद् अभिन्नः आत्मा, अहन्त्वाभाववद् अभिन्नं ब्रह्म इति अहं शब्दस्य अहन्त्वाभाववति लक्षणा वक्तव्या। अयं लाक्षणिकः प्रयोगः। यथा यद् रजतं सा शुक्तिः इतिवत् अहं ब्रह्म इत्यत्र अहन्त्वाभाववति आत्मनि लक्षणा। अवगतः अयं विषयः? बाधः नाम अस्ति खलु तत्र तदभाववत्ता बुद्धिः इति वर्तते। तर्कसङ्ग्रहे एकवारं पश्यतु। तदभाववत्ता बुद्धिर्वा किञ्चित् वर्तते अथवा तदभावः इति वा। एवञ्च तादृशबाधायां नाम तदभाववति सामानाधिकरण्यम् इति भवतु। एवं वक्तव्यं बाधायां सामानाधिकरण्यम्। अथवा बाधायां सामानाधिकरण्यं विनैव वक्तुं शक्यते अहं ब्रह्म इत्यत्र कथञ्चित् सम्भवति इत्यन्तरेणापि, किन्तु सौलभ्यम् अत्र भवति। परिच्छिन्नत्वादि भावना निवृत्तिः अत्र सौकर्येण आगच्छति। भवतु। अग्रे पठामो वा? अधिकरणान्तरं किञ्चित् पूर्वपक्षं दृष्ट्वा स्थापयामः अद्य। इतोपि 10 निमेषाः सन्ति खलु।
ಹೌದು. ಇತರ ಇತರ ಸಂಶ್ಲೇಷಾಧಿಕರಣಂ. इतरस्याप्येवम् असंश्लेषः पातेतु इति. पूर्वस्मिन् अधिकरणे बन्धहेतोः अघस्य स्वाभाविकस्य अश्लेषविनाशौ ज्ञाननिमित्तौ शास्त्रव्यपदेशान् निरूपितौ. पूर्वस्मिन् अधिकरणे किं कृतं? बन्धहेतोः अघस्य, अघः इत्युक्तौ मया उक्तं तद् बुद्धौ स्थापनीयं. पुण्यपापयोः उभयोरपि मिलित्वा अत्र अघशब्दार्थत्वम् अग्रे स्पष्टीभविष्यति, भाष्ये एव आगच्छति. एवञ्च सः स्वाभाविकः. स्वाभाविकः नाम यत्र कुत्रापि स्वाभाविकः, स्वाभाविकम् इति शब्दप्रयोगः भाष्ये दृश्यते, तत्र सर्वत्रापि अज्ञानसम्बद्धम्, अज्ञानजन्यं स्वभावः नाम अज्ञानम् इत्येव अर्थः स्वीकार्यः भाष्ये. स्वाभाविकम् इत्युक्तौ अज्ञानस्वभावजन्यम् इति. ओके. एवञ्च बन्धहेतोः अघस्य स्वाभाविकस्य अज्ञानजन्यस्य अश्लेषविनाशौ ज्ञाननिमित्तौ शास्त्रव्यपदेशान् निरूपितौ पूर्वस्मिन् अधिकरणे. धर्मस्य पुनः शास्त्रीयत्वात् शास्त्रीयेण ज्ञानेन अविरोधः इत्याशङ्क्य तन्निराकरणाय पूर्वाधिकरणन्यायातिदेशः क्रियते. वस्तुतः पूर्वस्मिन्नेव अधिकरणे इयं चर्चा समाप्ता, किन्तु अधिकशङ्कया अत्र यद्यपि अस्माभिः चिन्तितं खलु अघो नाम पुण्यपापयोः मिलित्वा विचारः इति, तत्र केवलम् अघशब्देन पापमेव स्वीकृत्य चिन्तयित्वा कस्यचित् अभ्युदिकाशङ्का स्यात्. पापस्य शास्त्रीय विद्या विरुद्धत्वात् शास्त्रीयया विद्यया पाप्मनः निवृत्तिः स्यात्, पुण्यस्य तु शास्त्रीयत्वाविशेषात् विनाशो न भवति. नाम एवम् इदानीम् एकः नाम एकेन राजसूययागः कृतः, अपरेण तु ज्योतिष्टोमयागः कृतः. राजसूययागस्य तु स्वराज्यप्राप्तिः फलं, ज्योतिष्टोमयागस्य तु स्वर्गप्राप्तिः फलम्. इदानीम् उभयोः परस्परं विरोधः अस्ति वा? नास्ति. उभयोः वैदिकत्वाविशेषात् उभयमपि फलं तेन कर्मिणा लब्धुं शक्यते. एवमेव यः ज्ञानी तेन मोक्षः अपि प्राप्तुं शक्यते, पुण्यफलं स्वर्गादिकमपि प्राप्तुं शक्यते इति अविरुद्धत्वात् पाप्मनः एव नाशः, पुण्यस्य नाशो नास्ति इति शङ्कायाम् अधिकरणमिदम् आरभ्यते. महोदय, वदतु. ज्ञानिनः कथं सर्वलोकप्राप्तिः? किं? ज्ञानिनः कथं सर्वलोकप्राप्तिः? पूर्वपक्षमात्रम्. अत्र पूर्वपक्षमात्रम्. अत्र भ्रमेणैव कथं प्रतिपादयन्ति नाम ज्ञानिनः अपि सर्वलोकं प्राप्य कथं प्रतिपादयन्ति? इदमेव बुद्धौ संस्थाप्य वदन्ति मोक्षो नाम लोकान्तरप्राप्तिरेव. एवञ्च लोकान्तरप्राप्तिः इदानीं ब्रह्मलोकं गच्छति, ब्रह्मलोकादनन्तरं पुनः स्वर्गलोकम् आगच्छति, तदा ज्योतिष्टोमयागफलं भुङ्क्ते. नाम ब्रह्मलोकः मोक्षो नाम ब्रह्मलोकप्राप्तिरेव. छान्दोग्ये 8माध्याये तत्र अपरब्रह्मविद्याफलं प्रदर्शितं खलु, दहरविद्यायाः फलं सत्यलोकप्राप्तिः. एवञ्च तल्लोकप्राप्तिरेव मोक्षः इति बहूनामस्ति भ्रमः. तादृश भ्रमेणैव अयं प्रश्नः. एवञ्च तल्लोकं गच्छति, किञ्चित् कालानन्तरं ततः आगत्य स्वर्गलोकेपि फलं भुङ्क्ते इति रीत्या एव केवलं भ्रममात्रेण अत्र प्रश्नं करोति, साम्यमादाय. वस्तुतः वदतु. वस्तुतः किमस्ति, जातिः इति वा निग्रहस्थानं भवति अत्र. नाम साम्यमात्रं दृष्ट्वा प्रश्नं करोति. इतर साम्यमात्रं दृष्ट्वा यथा बहुत्र भवतु क्वचित् तद् उदाहरणान्तरमस्ति. नाम यथा राजसूय ज्योतिष्टोमयागयोः
परस्परं फलजनकत्वे विवादः यथा नास्ति वैदिकत्वात्, एवमेव वैदिकत्वादेव अत्र विद्याफल ज्योतिष्टोमयागफलयोः अपि वैरुध्यं न स्यात् इति केवलं दृष्टान्तबलेन, नाम वैदिकत्वम् इति हेतुबलेन केवलम् अत्र प्रश्नं करोति। युक्तिः कापि नास्ति, अत्र व्याप्तिग्राहक तर्को वा कोऽपि नास्ति। अस्तु आचार्य। तत्र एवञ्च अत एव किमुच्यते, अत्रैव न्यायातिदेशः इति, न्यायस्य अतिदेशः, तस्यैव अधिकरणस्य प्रपञ्चः अत्र क्रियते केवलम्। इतरस्यापि पुण्यस्य कर्मणः एवम् अघवत् असंश्लेषः विनाशश्च ज्ञानवतो भवतः। इतरस्य नाम पुण्यस्य एवमेव अघवत् अश्लेष विनाशो भवत एव। कुतः? तस्यापि स्वफलहेतुत्वेन ज्ञानफल प्रतिबन्धकत्व प्रसंगात्। इदानीं अस्माभिः यथा चिन्तितं, इदानीं ज्योतिष्टोमयागेन यदि स्वफलं दातव्यं भवति तर्हि किं भवति? स्वर्गलोके जन्मान्तरम्। एवञ्च स्वर्गलोके जन्मान्तरम् इत्युक्तौ ज्ञानिफलविरुद्धमेव। ज्ञानिनः फलं किमस्ति? जन्मराहित्यं। जन्मराहित्यस्य जन्मवत्वस्य च परस्परवैरुध्यं वर्तते खलु। अतः परस्परं फलविरोधो वर्तते। अतः ज्ञानफलप्रतिबन्धित्व प्रसंगात् उभे उ हैवैष एते तरति। उभे पुण्यपापे उभे अपि अयम् एषः एते तरति, तीर्त्वा अग्रे गच्छति, मोक्षं प्राप्नोति इत्यादि श्रुतिषु दुष्कृतवत् सुकृतस्यापि प्रणाश व्यपदेशात् अकर्त्रात्मबोध निमित्तस्य च कर्मक्षयस्य सुकृत दुष्कृतयोः तुल्यत्वात्। किञ्च तदुक्तं खलु अस्माभिः, अश्लेषः कथं भवति? आगामिनः कर्मणः अश्लेषः ज्ञानानन्तरं तस्य कर्तृत्वभावना न भवति। कर्तृत्वभावना भावे यथा पाप्मोदयः न भवति तद्वदेव पुण्योदयोऽपि न भवति। एवञ्च युक्तिः उभयत्र समाना। अकर्त्रात्मावबोधनिमित्तस्य कर्मक्षयस्य सुकृतदुष्कृतयोः तुल्यत्वात्। किञ्च क्षीयन्ते चास्य कर्माणि इत्यत्र कर्माणि दुष्कर्माणि इति तत्र उक्तं वा? कर्मसामान्यस्य क्षयः तत्र प्रदर्शितः। क्षीयन्ते चास्य कर्माणि इति च अविशेषश्रुतेः। विशेषः कोऽपि न दृश्यते। सुकृतकर्मणः दुष्कृतकर्मणः इति नास्ति। सर्वाणि कर्माणि क्षीयन्ते इति अविशेषश्रुतेः। यत्रापि केवल एव पाप्मशब्दः पठ्यते तत्रापि तेनैव पुण्यमपि आकलितम् इति द्रष्टव्यम्। ज्ञानापेक्षया निकृष्टफलत्वात्। अवगतं खलु? यत्र तु केवल पाप्मशब्दप्रयोगः, यथा पुष्करपलाश आपो न श्लिष्यन्त एवमेवं विधि पापं कर्म न श्लिष्यते इति। पापं कर्म न श्लिष्यते इत्यत्र पाप्मशब्देन दुष्कृतवत् सुकृतस्यापि ग्रहणं कर्तव्यं ज्ञानफलापेक्षया निकृष्टत्वात् इति। तत्र पाप्मशब्देन उभयोरपि ग्रहणं कर्तव्यमेव। पठ्यते तत्र द्रष्टव्यं ज्ञानापेक्षया निकृष्टत्वात्। अस्ति च श्रुतौ पुण्येऽपि पाप्मशब्दः नैनं सेतुम् अहोरात्रे तरतः इत्यत्र सह दुष्कृतेन सुकृतमपि अनुक्रम्य सर्वे पाप्मानोतो निवर्तन्ते इत्यविशेषेणैव प्रकृते पुण्ये पाप्मशब्दप्रयोगात्। नैनं सेतुम् अहोरात्रे तरतः। इदानीं अहोरात्रवत् अहः पुण्यं रात्रिः पापम् इति बुद्धौ संस्थाप्य अहोरात्रे तरतः, अहोरात्रतरणं नाम पुण्यपाप्मतरणं नैव सम्भवति इति उपक्रम्य तदनन्तरं किं कृतं? सर्वे पाप्मानः अतः निवर्तन्ते, किन्तु अतः अस्मात् उपासनात् सर्वे पाप्मानः निवर्तन्ते इति पुण्येऽपि पाप्मशब्दं प्रयुज्य तस्य नाशः उच्यते। उभयोः उपक्रमेण एकस्यैव नाशः वक्तुं न शक्यते खलु। अतः उपक्रमबलात् पाप्मशब्देन
उभयोः पुण्यपापयोरुभयोरपि ग्रहणं वक्तव्यम् एवञ्च उभयोरपि अत्र नाशः भवत्येव। हम्म। हम्म। पातेतु इति तुशब्दः अवधारणार्थः। एवं धर्माधर्मयोः बन्धहेतोः विद्यासामर्थ्यात् अश्लेषविनाशसिद्धेः अवश्यं भाविनी विदुषः शरीरपाते मुक्तिः इत्यवधारयति। अत्र सूत्रे इतरस्याप्येवम् असंश्लेषः पातेतु, इतरस्यापि एवम् असंश्लेषः इत्येतावत्पर्यन्तम् असंश्लेषः विनाशः इत्युभयं प्रतिपादितं। प्रतिपाद्य पातेतु इत्युक्तं खलु। पाते नाम किम् इत्युक्तौ देहपाते सति, देहपाते सति किं भवति? अवश्यं भवति मोक्षः तस्य। एवञ्च ज्ञानेन पुण्यपापयोरुभयोरपि प्राचीनयोः नाशः जातः। उत्तरं नूतनं कर्म किञ्चिन् नोत्पन्नम्। एवञ्च ब्रह्मज्ञानेन सर्वकर्मनाशः सञ्जातः। प्रस्तुतस्य देहस्य पातेतु नाम तस्य आयुः पूर्त्यनन्तरं देहपाते सति तु अवश्यं भाविनी मुक्तिः इति अत्र सिद्धान्तः क्रियते। भवतु, अवगतं खलु? इदमपि अधिकरणम्। आं महोदय। आचार्य। भवतु, तर्हि अत्र स्थापयामः। अस्तु अस्तु। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि यः सर्वविद्यास्वरूपाङ्गाम् शारदां प्रणमाम्यहम्। शारदां प्रणमाम्यहम्।